इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः सुरेश चन्द शर्मा। आदौ मुख्य वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य प्रातः 11 वादने नवदेहल्याम् इंटरनेशनल मिलेट्स श्री अन्न सम्मेलनम् इत्येतस्य समारोहस्य उद्घाटनं विधास्यति। प्रधानमन्त्री नरेन्द्र मोदी बांग्लादेशस्य प्रधानमन्त्री पदासीना शेख हसीना च अद्य आभासीय माध्यमेन भारत बांग्लादेशयोः मध्ये प्रथमं सीम परम् ऊर्जा नलिकोपक्रमम् उद्घाटयिष्यतः। केन्द्रीयः रक्षामन्त्री राजनाथ सिंहः अद्य लखनऊ नगरे 50+14 शतं कोटि सम्मतानां 250+30 शतं विकास कार्याणाम् उद्घाटनं शिलान्यासञ्च विधास्यति। अपि च क्रीडा वार्तासु भारत ऑस्ट्रेलिययोः मध्ये क्रीड्यमानायाः त्रिस्पर्धात्मिकायाः एकदिवसीय क्रिकेट क्रीडा श्रृंखलायाः प्रथमा स्पर्धा भारतेन विजिता। अथ वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी अद्य प्रातः 11 वादने नवदेहल्याम् इंटरनेशनल मिलेट्स श्री अन्न सम्मेलनम् इत्येतस्य समारोहस्य उद्घाटनं विधास्यति। एतत् सम्मेलनं द्विदिवसीयं भविता। एतस्मिन् उद्घाटनावसरे प्रधानमन्त्री श्री नरेन्द्र मोदी एकां जनसभामपि सम्बोधयिष्यति। एतस्मिन् द्विदिवसीये सम्मेलने उत्पादकानां उपभोक्तृणाम् अन्येषां पक्षाणां च मध्ये स्थूलानन्नस्य प्रचारं जागरूकतां च समेत्य नैकेषु प्रकरणेषु विस्तृता श्रृंखला भविता। एतस्यां विस्तृत श्रृंखलायां नैकानि चर्चासत्राणि समायोजयिष्यन्ते। सम्मेलने एतस्मिन् षड् देशानां कृषिमन्त्रिणः अन्ताराष्ट्रियाः वैज्ञानिकाः पोषण विशेषज्ञाः स्वास्थ्य विशेषज्ञाः नवाचार सम्बद्ध जनाः अन्ये हितधारकाश्च भागं भजिष्यन्ति। प्रधानमन्त्री नरेन्द्र मोदी बांग्लादेशस्य प्रधानमन्त्री पदासीना शेख हसीना च अद्य आभासीय माध्यमेन भारत बांग्लादेशयोः मध्ये प्रथमं सीम परम् ऊर्जा नलिकोपक्रमम् उद्घाटयिष्यतः। एतत् ऊर्जा नलिकोपक्रमम् सीम परम् प्रथमं वर्तते। भारत बांग्लादेशयोः मध्ये एतस्य निर्माणे भारतीय पक्षतः प्रायशः 77+300 कोटि मितात्मिका राशि प्रवर्तिता। सममेव बांग्लादेश पक्षतः एतस्य निर्माणे प्रायशः 85+200 कोटि मितात्मिका राशिः प्रवर्तिता। केन्द्रीयः रक्षामन्त्री राजनाथ सिंहः अद्य लखनऊ नगरे 50+14 शतं कोटि सम्मतानां 25+300 विकास कार्याणाम् उद्घाटनं शिलान्यासञ्च विधास्यति। अस्माकं संवाददाता संसूचितवान् यत् रक्षामन्त्री राजनाथ सिंहः द्विदिवसीय यात्रायां लखनऊ नगरं प्रस्थास्यति। प्रथमं रक्षामन्त्री उद्योग व्यापार मण्डलेन रामलीला प्रांगणे समायोक्ष्यमाणे होलिका मिलन समारोहे भागं भजिष्यति। ततः मध्याह्ने कोल्विन प्रांगणे समारोहे एकस्मिन् विकास सम्बद्धानां नैकासां परियोजनानां उद्घाटनं शिलान्यासञ्च विधास्यति। समारोहे एतस्मिन् उत्तरप्रदेशस्य मुख्यमन्त्री योगी आदित्यनाथः अपि भागं भजिष्यति। अन्ते च क्रीडावार्तासु भारत ऑस्ट्रेलिययोः मध्ये क्रीड्यमानायाः त्रिस्पर्धात्मिकायाः एकदिवसीय क्रिकेट क्रीडा श्रृंखलायाः प्रथमा स्पर्धा भारतेन विजिता। मुम्बय्याः वानखेड़े क्रीडांगणे गतदिने समायोजिते द्वन्द्वे भारतेन ऑस्ट्रेलिया दलं 5 स्थोब पुरस्सरं पराजितम्। ऑस्ट्रेलिया दलेन प्रथमं दण्डेन क्रीडयता 88+100 धावनांकाः एव समर्जिताः। प्रत्युत्तरे केएल राहुलः रविन्द्र जडेजा इत्यनयोः क्रीडकयोः महत्वपूर्ण सहभागित्वेन भारतेन सरलतया द्वन्द्वं विजितम् इति वार्ताः।